ॐ अथ श्री दशरथकृत शनिस्तवन स्तोत्रम् विनियोगः। ॐ अस्य श्री शनैश्चर स्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप् छन्दः श्री शनैश्चरो देवता शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्री दशरथ उवाच कूणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किङ्पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्शगुणान्नदानैर्लोर्हेण नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रियाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिविष्यति। ॐ अथ श्री दशरथकृत शनिस्तवन स्तोत्रम् विनियोगः। ॐ अस्य श्री शनैश्चर स्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप् छन्दः श्री शनैश्चरो देवता शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्री दशरथ उवाच कूणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किङ्पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्शगुणान्नदानैर्लोर्हेण
नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहम् प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रियाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौर्यः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिविष्यति। अथ श्रीदशरथकृत शनिस्तवनस्तोत्रम् विनियोगः। अस्य श्री शनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप् श्रीशनैश्चरो देवता शनैश्चरप्रीत्यर्थे पाठे विनियोगः। श्रीदशरथ उवाच कूणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किङ्पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्षगुणान्नदानैर्लोर्हेण नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहम् प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रियाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौर्यः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिविष्यति।
अथ श्री दशरथकृत शनिस्तवन स्तोत्रम् विनियोगः। ॐ अस्य श्री शनैश्चर स्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप् छन्दः श्री शनैश्चरो देवता शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्री दशरथ उवाच कूणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किङ्पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्षगुणान्नदाने लोर्हेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रियाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिज्ञजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिविष्यति। ॐ अथ श्री दशरथकृत शनिस्तवन स्तोत्रम् विनियोगः। ॐ अस्य श्री शनैश्चर स्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप् छन्दः श्री शनैश्चरो देवता शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्री दशरथ उवाच कूणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किङ्पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्षगुणान्नदाने लोर्हेन नीलाम्बरदानतो वा
प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहाद्गतो यो न पुनः प्रियाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके। एकस्त्रिधारिग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिविष्यति। ॐ अथ श्रीदशरथकृत शनिस्तवन स्तोत्रम् विनियोगः। ॐ अस्य श्री शनैश्चर स्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप् छन्दः श्री शनैश्चरो देवता शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्री दशरथ उवाच कोणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किङ्पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्शगुणान्नदानैर्लोर्हेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहाद्गतो यो न पुनः प्रियाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके। एकस्त्रिधारिग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिविष्यति। ॐ अथ श्रीदशरथकृत शनिस्तवन स्तोत्रम्
विनियोगः। ॐ अस्य श्री शनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप् छन्दः श्री शनैश्चरो देवता शनैश्चरप्रीत्यर्थे पाठे विनियोगः। श्री दशरथ उवाच कूणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किङ्पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्षगुणान्नदानैर्लोर्हेण नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रियाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिविष्यति। ॐ अथ श्री दशरथकृत शनिस्तवन स्तोत्रम् विनियोगः। ॐ अस्य श्री शनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप् छन्दः श्री शनैश्चरो देवता शनैश्चरप्रीत्यर्थे पाठे विनियोगः। श्री दशरथ उवाच कूणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किङ्पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्षगुणान्नदानैर्लोर्हेण नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय।
प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रियाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्यष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौर्यः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिविष्यति। अथ श्री दशरथकृत शनिस्तवन स्तोत्रम् विनियोगः। ॐ अस्य श्री शनैश्चर स्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप् छन्दः श्री शनैश्चरो देवता शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्री दशरथ उवाच कूणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्शगुणान्नदाने लोर्हेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रियाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौर्यः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिविष्यति। ॐ अथ श्री दशरथकृत शनिस्तवन स्तोत्रम् विनियोगः। ॐ अस्य श्री
शनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप्छन्दः श्रीशनैश्चरो देवता शनैश्चरप्रीत्यर्थे पाठे विनियोगः। श्रीदशरथ उवाच कूणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किङ्पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्शगुणान्नदाने लोर्हेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रियाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिज्ञजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिविष्यति। ॐ अथ श्रीदशरथकृत शनिस्तवन स्तोत्रम् विनियोगः। ॐ अस्य श्री शनैश्चरस्तोत्रमन्त्रस्य दशरथ ऋषिः त्रिष्टुप्छन्दः श्रीशनैश्चरो देवता शनैश्चरप्रीत्यर्थे पाठे विनियोगः। श्रीदशरथ उवाच कूणोऽन्तको रौद्रायमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किङ्पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पर्श्वो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानि वेशाः पुरपत्तनानि पीड्यन्ते सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्युवैर्मार्शगुणान्नदाने लोर्हेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां
यो योगिना ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहाद्गतो यो न पुनः प्रियाते तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके। एकस्त्रिधारिग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिविष्यति।